शांति सर्वं शांति शांति रेवा शांति सामा शांति रे देखो शांति सर्विया राम एवा समा ेवसाविदुरयज्ञम् प्राहुर्यपत ए ब्रह्माणे तेन यज्ञामवतेन यज्ञम् भवति तेन मामनो ज्योतिरयुक्तान् मायश्च बृहस्पतिर्यज्ञामिमम् तन्नो त्वरीत यज्ञामन्तमिमम् दधातु विश्वदेवासह्यमादयम् तामोपतिसारे वै प्रतिसा नाम यज्ञो यत्रेतेन यागेन यायन्ते सर्वमेव प्रतिष्ठितम् भवति गणनम् त्वा गणपतिरङ्गवामहे प्रियानम् त्वाम् प्रियापतिरङ्गवामहे निधिनम् त्वा निधिपतिरवम् अवामहे वातो मम आमञ्जानि गर्वारम् मारति गर्वारम् नमो गणेभ्यो गणपतिरवसरो नमो नमो भ्रातेभ्यो भ्रातसतिरवसरो नमो नमो विरूपेभ्यो विश्वरूपेवसरो नमो नमः ॐ ऋषिचेतनिशिवमागणादेवदेन्नवोर्माहम् हरि ओम् वक्रतुण्डमासाय कोटि सूर्यासम् प्रभान्विघ्नम् कुरु मे देव सर्वकारेषु सर्वदा विनायकम् गुरु भानो ब्रह्मा विष्णु महेश्वरान् सरस्वती परमादौ सर्वकार्य सिद्धय सर्वमङ्गलमङ्गले सर्वासादिके त्रिनेत्र्यम्बिके गौरी नारायणी नमोऽस्तुते तदेव लग्नम् सुजिरम् तारावलम् चन्द्रवलम् तदेव विद्यावलम् जयवलम् तदेव लक्ष्मीपदे ते सम्राणि लावते सर्वेषाम् यच्छा सम्राणि सदरोद्वादन योगे प्रवेष्णो यत्र पार्थो धनुजः तत्र दिव्ये भोजे रुवाणि दिवन्यात्मजन्ताम् योगक्षेमान् सलिले सकलकल्याणम् तम् जनमित्तम् चरमरि सर्वस्वरम्बपाणेषु त्रयभुवनेश्वर देवाणि सञ्जनाधनाधीते स्मारन्दपाणे भैरवम् वन्दे काति भवानि महीकरणे कामौम् वक्रतुण्डमाताय कोटी पुरा सम्प्रवान्निर्विघ्नम् कुरु मे सर्वकारेषु सर्वदा ॐ त्रिवात्र ब्रह्मावचार्येत ॐ ॐ श्रीमन्माघनादेव ॐ श्रीमन्माघनादेव महेश्वराय नमः पाणि परिवारस्य सुस्मृति प्राप्तार्थे सकलपिण्डस्य सुस्मृति प्राप्त